सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदम्। ॐ सहस्रशीर्षं देवं
विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् ॐ सहस्रशीर्षं देवम् विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् ॐ सहस्रशीर्षं देवम् विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् ॐ सहस्रशीर्षं देवम् विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् ॐ सहस्रशीर्षं देवम् विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् ॐ सहस्रशीर्षं देवम् विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् ॐ सहस्रशीर्षं देवम् विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् ॐ सहस्रशीर्षं देवम् विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम्